बेसिक्स् स्तरस्य चित्रमुद्रणं पश्यामः। नमो नमः। मम नाम अनुश्रीराम। अधुना मम छात्राः लोभदोषविषये लघुनाटिकां प्रस्तुत्यन्ति। आगच्छन्तु, वयं पश्यामः। सुप्रभातम्। अधिकः विषयः अस्ति। महोदय, अद्य श्यामे मम स्वर्णमाला ऋणं कृत्वा न प्रतिप्रयच्छति। रमा, त्वं हारं ऋणं कृतवती वा? किमर्थं न प्रतिप्रयच्छति? महोदय, कृपया गतसप्ताहे घटितं शृणुत। स्वागतम्। सुप्रभातं श्यामे। अद्य रात्रौ त्वदीयं महत् पात्रं किञ्चित् कालं मम कृते ददातु। अद्य मम गृहे अतिथयः आगतवन्तः। सर्वेषां कृते पायसं पाकयितुं महत् पात्रम् आवश्यकम्। अत्र पात्रं स्वीकरोतु। धन्यवादः। किञ्चित् पायसम् अपि ददातु। तव पात्राणि स्वीकरोतु। धन्यवादः। किन्तु अहं केवलम् एकं पात्रं दत्तवती। अत्र 2 पात्रे स्तः। अहो, अहं तव पात्रं मम विशेषकोशे स्थापितवती। प्रभाते दृष्टवती यत् तव पात्रम् एका लघुपात्रेण जातम्। मातृपात्रं तव एव, अतः पुत्रपात्रं तव एव। सत्यं सत्यम्, उत्तमं वचनं। धन्यवादः। किं पात्रं जातं? पुत्रपात्रमपि अस्ति? महोदये, इदानीं गतसप्ताहे यत् अभवत् तत् शृणुत। स्वागतम्। श्यामे, मम कृते तव स्वर्णमालां किञ्चित् कालं याचेत्। श्वः मम भगिन्याः पुत्रस्य विवाहः अस्ति। सा माला कोशे स्थापयिष्यति। अहं 2 माले प्राप्स्ये। स्वीकरोतु। धन्यवादः। कोशे स्थापयतु। किञ्चित् अपि न अभवत्। अहं मालां न प्राप्स्याम्। एनं कारागृहं नयतु। हमे कथम् अभवत्? श्रोतुम् इच्छामि। तं दुःखवार्तां वदामि। कृपया वद। मम शिरः विदीर्णं भवति। यथा पूर्वं मालां कोशे स्थापितवती, किन्तु महोदये, एषा मालां प्रसवे मृतः। सा माला स्वर्गं गतवती। सा मिथ्यं वदति। स्वर्णमाला कथं म्रियते? यदि पात्रं प्रसवेत् तर्हि स्वर्णमाला अपि म्रियते। धन्यवादः। मम नाम वैदेही। धन्यवादः। मम नाम श्रिया। धन्यवादः। मम नाम कृताञ्जलि। धन्यवादः भगिनी। इदानीं सुभाषितं वक्तुं साहुल् छात्रां प्रार्थयामि। महिमा तीर्थ श्रीकर। नमस्ते, मम नाम महिमा। पुनः एकवारं सुभाषितं वदामि, सर्वे अनुवदन्तु। न कश्चिदपि जानाति किं कस्य स्वो भविष्यति, अतः स्वः करणीयानि कुर्याद् अद्यैव बुद्धिमान्। अन्वयः। स्वः कस्य किं भविष्यति इति कश्चित् अपि न जानाति, अतः बुद्धिमान् स्वः कार्याणि अद्य एव कुर्यात्। पुण्यस्य फलम् इच्छन्ति, पुण्यं नेच्छन्ति मानवाः। फलं पापस्य नेच्छन्ति, पापं कुर्वन्ति यत्नतः। अन्वयः। मानवाः
पुण्यस्य फलम् इच्छन्ति किन्तु मानवाः पुण्यं न इच्छन्ति। मानवाः पापस्य फलं न इच्छन्ति किन्तु मानवाः यत्नतः पापं कुर्वन्ति। पुनः एकवारं सुभाषितं वदामि, सर्वे अनुवदन्तु। पुण्यस्य फलम् इच्छन्ति पुण्यं नेच्छन्ति मानवाः, फलं पापस्य नेच्छन्ति पापं कुर्वन्ति यत्नतः। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे साधवो नहि सर्वत्र चंदनं वने वने। अर्थम माणिक्यं शैले शैले न भवति, मौक्तिकं गजे गजे न भवति, साधवः सर्वत्र न भवति, चंदनं वने वने न भवति। अहं वदामि, कृपया अनुवदन्तु। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे साधवो नहि सर्वत्र चंदनं न वने वने। धन्यवाद। बहु सम्यक्, धन्यवादः। नेपर्विल् PK4 छात्रः अनीशः इदानीं कथा वदति। मम नाम अनीशः। अहम् एकां कथां वदामि। अलसः शलभः। एकम् उद्यानम् अस्ति। उद्याने एकः शलभः वसति। सः सदा अलसः। सः कार्यं न करोति। सः सर्वदा क्रीडति। सः पिपीलिका पश्यति। पिपीलिकाः कार्यं कुर्वन्ति। हे पिपीलिके, भवती किमर्थं कार्यं करोति? हे शलभ, अहम् अन्नं सङ्गृह्णामि। अहं कार्यां करोमि। शलभः उपहसति। अधुना ग्रीष्मकालः। वातावरणं सम्यक् अस्मि। मया अहं क्रीडतु। इदानीं कार्यं न आवश्यकं। भवती मूर्ख। पिपीलिका वदति। शलभ शीघ्रम् एव शीतकालः आगच्छति। सदा भोजनं न भवति। अतः अहम् इदानीं कार्यं करोमि। शलभः वदति, अस्तु, अहं क्रीडामि, गायामि, नृत्यामि, कार्यं न करोमि। भवती अनवसरं कार्यं करोति। शीतकालम् आगच्छतः सर्वं शुष्कं भवति। भोजनं नास्ति। शलभः बुभुक्षितः। कुत्रापि भोजनं नास्ति। सः ददति। पिपीलिका वदति, भवान् अलसः। ग्रीष्मकाले कार्यं न कृतवान्। अहं भोजनं न ददामि। पिपीलिका द्वारं पिधाति। शलभः दुःखितः भवति। अहं मूर्खः। अहम् अलसः। इदानीं कष्टम् अनुभवामि। किञ्चित् कालानन्तरं द्वारम् उद्घाटितम् अस्ति।
पिपीलिकाः शलभः अन्तः आह्वयति शलभाय अन्नं ददति शलभः क्षम्यताम् अहं पुनः अलसः न भवति अहम् इति वदति कथायाः नीतिः कार्यं समये करोतु अलसः मा भवतु। इदानीं वक्तुपरिचयः कर्तुम् हरनाथं महोदय प्रार्थयामि। नमः सर्वेभ्यः। अत्र उपविष्टः वर्तते श्रीमान् पद्मनाभन् महोदयः। सः अस्य संस्कृतभारत्याः ज्येष्ठकार्यकर्ता अस्ति। सः हिन्दू यूनिवर्सिटी आफ् अमेरिका द्वारा MA संस्कृतम् इति अपि कृतवान्। अस्य वार्षिकोत्सवस्य अद्यतनवक्ता सः एव अस्माकं कृते। सः इदानीम् अस्माकं कृते उद्बोधनं प्रसादयति। तस्मै हार्दं स्वागतं वितनोमि। महोदय कृपया आगच्छतु। धन्यवादः हरिनाथ जी। नमस्ते सर्वेभ्यः। अत्र अस्माकं ज्येष्ठकार्यकर्ताः लक्ष्मीनारायण महोदय नमस्कारं कृत्वा अस्माकं बान्धवजनाः सन्ति। संजय महोदयः HSS तः, अनन्तरं निर्मला भगिनी अपि OF BJP तः स्वागतं सर्वे। ज्येष्ठकार्यकर्तारः सर्वे सन्ति। तेषां मम नमस्कारं वदामि। अनन्तरं छात्रान् बालकान् अपि अस्माकं मम नमस्कारं वदामि। अत्र उमा उक्तवती किमपि वदतु इति। किमपि वक्तुं बहवः सन्ति, परन्तु अत्र ये घोषः सन्ति संस्कृतं सर्वत्र संस्कृतं सर्वेषाम् इति एकः वाक्यमस्ति। सो संस्कृतं सर्वत्र अस्ति खलु, संस्कृतं सर्वेषाम् अस्ति। सो संस्कृतं पठनाय को लाभः, संस्कृतं कुत्र अस्ति इति वयं सामान्यविषयः इदानीं चिन्तयामः चेत् सर्वे वदन्ति मन्दिरे अस्ति। यदा मम प्रथमवर्गे अहं पृच्छामि भवान् किमर्थं संस्कृतं पठति, ते सर्वे वदन्ति विष्णुसहस्रनामं पठितुम् अर्थमवगमनार्थम्, अथवा गीतायाम् अर्थमवगमनार्थम्, अथवा उपनिषत् इत्यादि अर्थमवगमनार्थम् अहं पठामि इति वदन्ति। सत्यं, निश्चयं तेषाम् अर्थावगमनम् आवश्यकम्। तदर्थम् अस्माकं जीवने सफलता भवन्ति। यानि वाक्यानि शास्त्रे उक्तं ते संस्कृतेन वयम् अवगच्छामः चेत् निश्चयं सफलता भवति इति भवति। परन्तु संस्कृतस्य विभागः केवलं शास्त्रे वा इति प्रश्नः अपि उदयति। सो पश्यतु, ये वदन्ति भवन्तः विष्णुसहस्रनामं महिषासुरमर्दिनी स्तोत्रम् इत्यादि भवन्ति, ते मन्दिरे सन्ति इति। ते सर्वे प्रायः 5 अथवा 10% संस्कृतवाङ्मयम् इति भवति। So प्रायः 5 to 10% of the whole Vangmayam of Sanskritam is all the shastras that we are talking about, right? The Devata Mantram and all those things. Now beyond that, what can we do? So te bhavantah sarve ev kartum ichchana icchanti prayah. Parantu किं कुर्मः तत्र बहवः विषयाः सन्ति। कानिचन विषयाः उदाहरणं गणितशास्त्रम् अस्ति, संस्कृते गणितशास्त्रमपि अस्ति, संस्कृते ज्योतिषशास्त्रमपि अस्ति। महोदयेन उक्तं पूर्वं कथं कृष्णस्य अनन्तरं कालस्य अनन्तरम् इदानीं वयं गणयामः इति महोदय पूर्वम् उक्तवान्। अथवा तद्विहाय साहित्यशास्त्रमपि अस्ति। बहुविधसाहित्य इत्युक्ते साहित्यम् इत्युक्ते तत्र साहित्यस्य व्याकरणमपि अस्ति, कथं काव्यं रचनीयम् इति। सो पूर्वम् अस्माकं वयं पश्यामः चेत् पूर्वतनकाले काव्यानि अथवा नाटकानि भवन्ति चेत् तत्र शोकविषयः कोऽपि तत्र न प्रदर्शयन्तः। उदाहरणम् इदानीं पश्यतु, चलनचित्रे सर्वदा शूटिंग् सीन्स् एव भवति, वयलेन्स् भवति। तादृशम् अस्माकं काव्ये नास्ति। सर्वदा अस्माकं काव्ये साधुतया भवति, उत्तमरीत्या तादृशवचनानि भवन्ति चेदपि तत् बैक्ग्रौण्ड् मध्ये भवति।
तदेव भरतशास्त्रे उक्तं. So you should not show the negative things. You should show the positive things. You should show the love, and you should show all these navarasas and all those things. So तादृश विषयाः बहवः सन्ति. So you can learn all the sahityams and all those things. तेषां विषयाः कथं वयं प्राप्नुमः चेत् संस्कृतभारत्याः बहवः कार्यक्रमाः सन्ति. इदानीं बहवः जनाः अत्र प्रथमवर्गं कृतवन्तः. प्रथमवर्गानन्तरं द्वितीयवर्गं भवति, द्वितीयस्य अनन्तरं तृतीयं भवति इति क्रमशः भवति. परन्तु कालेन भवन्तः किम् इदानीं भवतः लक्ष्यं किम् इति भवन्तः चिन्तयन्ति चेत् एतादृश संस्कृतकार्यं किमपि वयं स्वीकरोमि, अहं स्वीकरोमि इति चिन्तयन्तु. इत्युक्ते you can choose sahityam, you can choose ganitashastram, you can choose jyotisham. All these things are very naturally built into the Sanskritam language. So to understand that, you need to have the Sanskritam background. That is very fundamental to that. Kimartam ityukte, if you take a small shloka in Gita, for example, or if you take any shloka, if you understand through Sanskritam, it gives you a very good, you enjoy that shloka. Same thing, if you understand the Shastras of Sanskritam, you can enjoy that. Ityuktva, aham idanim viramami, anantaram, धन्यवादः. धन्यवादः महोदय. इदानीं शाम्बर्ग् वर्गस्य छात्रः आरव श्लोकान् वदति. मम नाम आरव. पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, गायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्. इदानीं शाम्बर्ग् अभ्यासदर्शिनी वर्गस्य रूपकं पश्यामः. अभ्यासपुस्तकं च अभ्यासदर्शिनी वर्गस्य रूपकं पश्यामः. तस्य प्रदर्शनात् पूर्वं किञ्चित् इंट्रोडक्शन् करोमि. प्रथम द्वितीय स्तरीय छात्रौ कार्तिक महोदयः, रोणक महोदयः च तत्वत् जीवत्वम् इति एतत् विषयम् अधीतवन्तौ स्तः. अस्माकं कृते सवक्तुम् इच्छन्तौ स्तः. ताभ्यां स्वागतम्, आगच्छेतम्. श्री गुरुभ्यो नमः. मम नाम कार्तिकः. मम सौभाग्यं यत् अहं सदाशिवब्रह्मेन्द्रस्य कृतिं नाम तत्त्वज्जीवत्वम् इति ज्ञातवान्. अस्य गीतस्य सारम् अहं सरलशब्दैः कथितुं प्रयासं करिष्यामि. यदि दोषः भवति चेत् कृपया क्षम्यताम्. एषा कृतिः आत्मस्वरूपं दृष्टान्तैः बोधयति. काश्चन दृष्टान्तान् पश्यामः. प्रथमदृष्टान्तान् चन्द्रप्रतिबिम्बः. यथा जलमध्ये द्वितीयचन्द्रः दृश्यते, यथा दर्पणे प्रतिबिम्बं दृश्यते, एवं जीवात्मा अपि ब्रह्मणः प्रतिबिम्बरूपेण एव अस्ति. द्वितीय दृष्टान्तः भ्रान्तिदर्शनं यथातरो स्थाणो नरारूपं दृश्यते, यथा मारुभूमौ मृगतृष्णिकायां सूर्यकिरणेषु जलं दृश्यते. एवं भ्रमेण जीवः ब्रह्मणः भिन्नः दृश्यते. तृतीय दृष्टान्तः सुप्तौ रजतं
रज्जौ सर्पः मुक्तशुक्तौ मुक्तम् इति भवति मुक्तशुक्तौ रजतम् इति इव दृश्यते रज्जौ सर्पः इव दृश्यते परन्तु एते सर्वे असत्यं तथैव जीवस्य ब्रह्मणः भिन्नता अपि केवलं भ्रान्तिः कस्मात् एषा भ्रान्तिः अस्फुटदर्शनात् अल्पप्रकाशनात् अथवा अविद्यया एवं भ्रान्तिः भवति एषा तत्त्वबुद्धिः मम गुरुणा प्रदत्ता तस्मै गुरुवे नमः यः मम अज्ञानं दूरं कृतवान्। श्री गुरुभ्यो सर्वे धन्यवादाः। इदानीं नेपर्वल् अभ्यासपुस्तकवर्गस्य रूपकं पश्यामः। सर्वे नमस्कारः। अद्यं वयम् एकस्य लघुग्रामस्य दाबाविषये कथाम् आनयामः। तथा त्रयः च बृहन्नगरस्य अतिथयः बृहद्दूरवाणीयुक्ताः आगच्छन्ति। दाबा स्वादिष्टैः भोजनैः परिपूर्णा अस्ति, परन्तु एतत् अतिथयः खादितुं न इच्छन्ति। एतत् अस्माकं रूपकं सेल्फी पूर्णम् उदरं रिक्तम्। मम अति बुभुक्षा अस्मि। भोजनपत्रे किम् अस्ति? स्वागतं महोदय। उपविशतु उपविशतु। अस्माकं कृते मसाला वडा, मसाला डोसा, पूरी सब्जी, ढोकला च सन्ति। किम् इच्छति? अहो, एतत् स्थानम् एतावत् सुन्दरमस्ति। अहं कन्या डोसा खादति इति सोपि जानामि। तैलं विना अत्र किमपि अस्ति वा? अस्माकं कृते जलम् अस्ति। कूपात् इच्छति वा? बिस्लरी जलम् अस्ति वा? न अस्ति। मिशिगन् नद्यां जलम् अस्ति। महोदय, पूरी तप्ता वा? आम्, इदं विशालं क्लोस्। आम् इदं विशालं तैलतप्तं च अस्ति। अहो न तैलं मम शत्रुः, अहं न खादामि। अथ किमर्थं दाबा आगतः? मम दोसा भविष्यति, परन्तु ओहो, अत्र आगच्छति। न मसाला, न नवनीतं, न घृतं, केवलं चट्नी। न तिष्ठतु, नारिकेलं मां तृप्तं करोति। अतः भवतं किम् इच्छन्ति? मम दोसा इच्छामि, केवलं सति कृते। अत्र हरितचाय अस्ति वा? अस्माकं कृते कटिंग चाय अस्ति, क्षीरशर्करेण सह। इच्छति वा? आम्, मम कृते शर्करा मास्तु, केवलं गन्धं पर्याप्तः। अहो महोदय, तत् पीतं वस्तु किम्? अतः विशेष ढोकला। बादामपिष्टेन सह कर्तुं शक्नोति वा? एतत् कीदृशं पाककृति? चिन्ता मास्तु, कृपया मम कृते एक ढोकलापात्रम् आनयतु। मम कृते एकं चाय आनयतु। अहं दोसा इच्छामि। धन्यवादः।
एतत् सिद्धम् अस्ति। एतत् मसाला दोसा पश्यतु। चाय अति सुन्दरमस्ति, गन्धं पर्याप्तम्। आं पश्यतु, परन्तु मा खादतु, टिक्टाक् गृह्णामः। न कश्चित् एकं द्वंशं कृतवान्। मम ढोकला अन्तः रोदति। अहं टिक्टाक् मध्ये स्थापयामि। एतावत् पर्यन्तं सर्वोत्तमं भोजनम्। जनाः न खादति, दूरवाणी खादति, उदरं रिक्तं किम्? भवन्तः सर्वाणि क्लिक् स्वीकर्तुं शक्नुवन्ति, परन्तु भोजनं न विस्मरन्तु। धन्यवादः। मम नाम हरीशः। मम नाम नीशा। मम नाम नीमा। मम नाम नियतिः। मम नाम विमल। धन्यवादः। शाम्बर् गीता सोपानवर्गस्य रूपकं पश्यामः। सर्वेभ्यः नमस्कारः। अस्माकं शिक्षकः कल्याण महोदयस्य कृते कोटि धन्यवादः। भारते क्रिकेट् क्रीडा न इति धर्मः। एतत् सौरभ गाङ्गुली, वीरेन्द्र सहवाग एवं अनिल कुंबले च त्रयाणां प्रसिद्धानां क्रिकेट् क्रीडकानां मध्ये एतत् विनोदपूर्ण वार्तालापम् अस्ति। अहं चिन्तितवान् यत् निवृत्तेः अनन्तरं किञ्चित् विश्रामं करिष्यामि, कानिचन विज्ञापनानि करिष्यामि, किञ्चित् क्रीडा टिप्पणीं करिष्यामि, किन्तु यदा दादा स्वस्य गूग्लिं शिक्षितुम् आरब्धवान् तदा मम जीवनम् अतीव कठिनं जातम्। हे वीरो, अत्र एका गूगली अस्ति। जिंगल बेल्स इति गीतं कस्य उत्सवस्य कृते लिखितम् आसीत्? क्रिस्मस् उत्सवस्य कृते एव आसीत् अवश्यं दादा। असाधु असाधु, भवान् उत्तरं विना मित्रम्। अनिल भ्राता, मम भवतः कृते एका गूगली अस्ति। नमस्कारः दादा। नमस्कारः। KL राहुलस्य नामकरणं कस्य प्रसिद्धस्य वल्लकन्दुकक्रीडस्य नाम्ना प्रेरितम् आसीत्? दादा, कृपया मां पीडात् कुरुत। भवान् न जानाति वा? अहं जानामि दादा, द्राविडः खलु? असाधु असाधु, भवान् जम्बो न, भवान् डम्बो असि। दादा, कुतः सर्वाः गूगलीः प्राप्नोति? गूगलतः एव। भवतः जानाति किं यत् सः स्वस्य नाम किं कथयति? अहं जानामि, सः स्वस्य नाम सौरभ गाङ्गुलीः कथयति। दादा महोदयस्य गूगलीभ्यः कोऽपि पलायितुं न शक्नोति। हे वीरु, कथयतु, आरम्भे क्रिकेट् क्रीडायां कति दण्डाः आसन्? अहं दादा महोदयेन प्रश्नान् न सम्भालितुं शक्नोमि। मम विचारः अस्ति, यदि दादा गूगलतः स्वस्य गूगलीः प्राप्नोति तर्हि उत्तराणि अपि गूगल मध्ये भवेयुः ननु? दादा महोदयेन गूगलस्य विज्ञापनं कारयामः। तद्विधं सः प्रेक्षकाणाम् उपरि स्वस्य गूगलीं क्षिपति। वयं च मुक्ताः भविष्यामः। सम्यक् विचारः मित्र।
क्षम्यताम् अनिल, क्षम्यताम् वीरु। अहं जानामि, अहं भवन्तौ मम गूगलीभिः बहु कष्टं कृतवान्। चिन्ता मास्तु दादा। केवलम् एतस्य उत्तरं ददातु। यत् शीतलान्तरं -40 डिग्री फ़ारेन्हाइट् अथवा -40 डिग्री सेंटिग्रेड वा? धन्यवादः। मम नाम दीपा। मम नाम श्रीविद्या। मम नाम आनंद। धन्यवाद।